Guys, Jay Jagannath, welcome to my blog. ଆଜି ମୋର ଫାର୍ଷ୍ଟ ବ୍ଲଗ୍। ଆଜି ଆଖଣ୍ଡଳୀ ମେଳା ପୂଜା ଅଛି। ଦେଖାଉଛି ମାମା ଆଉ ନନାଙ୍କ ବି ଆଉ ଠାକୁର। ଦେଖନ୍ତୁ ଗାଇସ୍, विश्वन्द्यं विश्वन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं त्रिपुरान्तकरं देवा चूडाचन्द्र महायुते व्याघ्रो चर्म परिधानं शिवायाम्यहं। नमस्ते रुद्रवन्नमोदभ्य नमः, बाहुभ्यो नमः, शम्भसदाशिवे नमः, श्री श्री अखण्डेश्वराय नमः नमः। ଦେଖନ୍ତୁ ଗାଇସ୍, ମାନେ ମାମାଙ୍କୁ ସମର୍ପୟାମି, ନିବେଦୟାମି, ନମସ୍କରୋମି। ମାମା ନା। ଠାକୁରଙ୍କ ଆଡ଼େ କର। ଠାକୁରଙ୍କ ଆଡ଼େ କହି ଦେଖନ୍ତୁ ଗାଇସ୍, ମାନେ ମୁଁ କ୍ୟାମେରାଟା ବଡ଼ ପୁରା ଉପରକୁ ଟେକିଦେଲି ବୋଲି କାନ୍ତି। ପୂଜା ଚାଲ ଦେଖିବା ଗାଇସ୍, ମାନେ ପୂଜା। ପୁଣି ମାମା। ज्येष्ठ मासे कृष्णपक्ष तृतीय तिथौ वासरे बृहस्पति वासरे नाम नक्षत्र धनुराशि स्थिते। ଗାଇସ୍, ତାପରେ କଥା ହେବା ପୂଜା ସରି ସାରିଲା ପରେ। ଜଗଲଗ୍ନ କରଣ ମୁହୂର୍ତ୍ତ କାଂଶକେଷୁ ଏବଂ ଗୁର୍ବକ୍ତ ଗଣବିଧି ବିଶେଷଣ ଜ୍ୟେଷ୍ଠା ପୁଣ୍ୟ ଜଗତ୍ରଜେଷୁ ପୁଣ୍ୟ ଜଗତ୍ରଜେ ପୁଣ୍ୟମେ ଶିବାନः ସୁଜିତ ବରୁଣ ସୋଧରପତ୍ନ୍ୟାः लिपिकादिव्यानं तस्य कैकवाचिक मानसिक संसारिक धर्म अर्थ काम मुख्य चतुर्वर्ग प्राप्त्यर्थे अस्मत् राधकुमारी शुभेच्छार शुभेच्छार सर्व इष्ट कष्ट खण्डनार्थे ग्रहदुर्दशा दुर्गणाधिपतपदन्विसाधनार्थे विद्या आयु आरोग्य ऐश्वर्य प्राप्त्यर्थे विद्या बुद्धि आयु सकृति प्राप्त्यर्थे तस्य सपरिवारस्य सर्वमङ्गलतार्थे जे जे ग्रह अनिष्ट सूचकार्थे तेषां सन्ध्यार्थे अशुभफलप्रत्यार्थ शुभफलप्राप्त्यार्थे सदा शिवस्य अखण्डेश्वराय पूजा पूर्वगणपत्यादि पुण्यपदाभ्य पूजन श्री अखण्डेश्वराय पूजा पूर्वक गणपत्यादि पुण्यपदाभ्य पूजन संकल्पित कर्म सिद्धिरस्तु, श्री संगणमस्तु, संहत संहत शुभानि भवन्तो। ॐ जज्याकृतुर्मजधौदरकमं ज्योतिषां ज्योतिरेकः तन्मे मनस्य सङ्गणमस्तु, संहत संहत शुभानि भवन्तो। त्वं ब्रह्मादं विष्णुदं रुद्र प्रजापति गणमातुर्य त्वं ब्रह्मादं विष्णुदं रुद्र प्रजापति नाथ ब्राह्मणाय ब्रह्मस्वरूप ब्राह्मणाय चिरस्तु, ब्राह्मणाय स्वस्ति भवन्तु, ब्राह्मणाय स्वस्ति, कल्याणि भवन्तु न भवन्तु। ମ୍ୟାଡ଼ାମ, ଗୋଟେ କାମ କରନ୍ତୁ, ତାକୁ ସେଇଠିକି ଥୋଇ ଦିଅନ୍ତୁ କବାଟ। ଏଇଟା କୋଉଠିକି ହେଲେ ପୁରାଟା ହେଇପାରିବ ଜାଣିପାରୁନି। ସାଇଡ଼କୁ ସେଇଠିକି ରଖିଲେ ଆପଣ ଦେଖାଯିବ। ବନ୍ଦ କରନ୍ତୁ, ଆଉ ପଜ୍ ମାରିକି ଯାଆନ୍ତୁ। ଷ୍ଟାର୍ଟ, ପୁଣି ସେଇଠୁ ରିଷ୍ଟାର୍ଟ। ଉଠୁ ଉଠୁ ଉଠୁ, ମୁଁ ନିଜରେ ବସିଛି। ମୁଁ ପଦାରେ ବସିଛି ନା। କ୍ଷୀର ପକାବ, କ୍ଷୀର ମାମା। ପଞ୍ଚାମୃତ। ଓମ ନମଃ ଶିବାୟ ମହାଦେବ ରଜବଲ୍ଲଭାୟ ଜୟ ମହାଦେବ ଖଣ୍ଡେଶ୍ୱରାୟ କାଳ ଭବନ୍ଦନ ଭବନ୍ଦ ଜହସ ଶରୀରା ପୁରୁଷ ଦସ୍ତାକ୍ୟ ସର୍ଜବାଦ ବିଶ୍ୱଧାରତ୍ୱ ଦ୍ୱାଦେଶ ସାଙ୍ଗଳ ପୁରୁଷେବଦಂ ସର୍ବಂ यद्भूतं यस्य व्योमतां श्रीराम चैतन्ये देवाय महादेव खण्डेश्वराय पुण्यं स्नानार्थे गङ्गादेव गङ्गा उदापदेवा पयस्मिन्वदा जलस्नापदो शिवाय देवदुर्सन्धि कृष्णं गङ्गेश्वरमेश्वराय सरस्वती नमोदे सिन्धुगावरि जलस्मिन् सन्निध्ये भव। ॐ नमो भगवते नमः शिवाय महारुद्राय शिवाय महादेवाय खण्डेश्वराय नवागस्वरूपाय खण्डेश्वराय स्नान्यकाले भवन्दनः भवन्तः। ॐ श्री श्री प्रणदिष्टमन्दस्य वदमातृषे भरद्वाज ऋषे रघुजदर्शमधर्माणि सन्दासि चैतन्य रूपा प्राणशोदाग्रकं ब्रह्मा विष्णु शतवतारकतशतकृष्ण यादु शक्ति शक्ति वकार कर्म कर गुण गामी शक्ति ओम झं रंग रंग बं झं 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 हं नमो प्राणे प्राण। शिवाय महारुद्र प्रतिष्ठापने महारुद्र प्रतिष्ठापने नमः शिवाय महारुद्र नमः शिवाय महारुद्राय प्रवल्लभाय श्री सिद्धवाय महादेवाय प्रतिष्ठापन हृदयगन्धनवन्धद्वारधरादष्टवः नित्यप्रसन्नश्री सर्वभूतानां सर्वविघ्नविनाशः श्री महागणाधिपति पूजा पूर्वकः व्याकरणस्य सदाशिवस्य अखण्डस्य हृदयगन्धक नमः शिरस्य सिन्धुरेव सर्वं सिन्धुरेव प्रद्युनेषु गणाजवादप्रेञ्जुहदस्य धारसमाधि कष्टाभिन्ननिपुण्यानम् ओं नमः शिवाय महारुद्रप्रतिवल्लभाय सिद्धिवाय महादेवाय उल्लदं समर्पयामि। अवत्रिदलं त्रिगुणाकारं त्रिनेत्रचत्रयुधं त्रिजन्म पापसंहार एकबिल्लं शिवार्पणं नमः शिवाय महारुद्रशि देवादेव महादेवाय खण्डेश्वराय मोहनपुत्र शिवपुत्र सृजति वीरब्रह्मणेश्वर धर्मज्ञान तस्य कैकवाचिकमनसिक संसारिक धर्म काममोक्ष चतुर्वर्ग प्राप्त्यार्थे सपरिवारस्य सर्वमदार्थ सन्तजातकुमारी शुभेच्छार सर्वमभिष्टप्रणार्थे विद्यायु आरोग्य ऐश्वर्य प्राप्त्यार्थे सदाशिवाखण्ड सदायुलतं समर्पयामि। ओं त्रिशाखाबिल्लपत्रे च अछिद्रे कवळे शुभे तव पूजा करिष्यामि। बिल्लपत्र शिवारुणस्य विश्वनाथाखण्डेश्वरायुलतं समर्पयामि। आं सर्वत्रैलोक्यकर्तारां सर्वत्रैलोक्यपालनं सर्वत्रैलोक्यहर्तारः बिल्लपत्र शिवारुणस्य विश्वनाथाखण्डेश्वरायुलतं समर्पयामि। अं काशीक्षेत्रनिवासं च कालभैरवदर्शनम् अघोर पापसंहारम् एकबिल्ल शिवार्पणस्य अखण्डेश्वराय बिल्लदं समर्पयामि। अं दर्शनं बिल्लपत्रस्य स्पर्शनं पापनाशनम् अघोर पापसंहार एकबिल्ल शिवार्पणस्य महाबिल्लस्य अखण्डेश्वराय देवाय महादेव अखण्डेश्वराय मुदानोत्तरचकुण्डवंशोत्तर तस्य सपरिवारस्य सर्वमङ्गलतार्थे सर्वग्रहपीडानिवारणार्थे जय जयग्रहानिष्टसूचकार्थे तेषां सन्ध्यार्थे नमः शिवाय महारुद्राखण्डेश्वराय देवाय महादेवाय बिल्वदं समर्पयामि। ओं त्र्यम्बकं यजामहे सुगन्धि वृष्टिवर्धनमद्वारसंहार मुत्तमक्ष्यमामृतनमः शिवाय महारुद्रप्रतिवल्लभाय अखण्डेश्वराय बिल्वदं समर्पयामि। बिल्वदलाधिपुष्पं त्र्यम्बकं यजामहे सुगन्धि वृष्टिवर्धनम् अर्वारगन्धादमुत्रमक्ष्यमामृतात् ओं त्र्यम्बकं यजामहे सुगन्धि वृष्टिवर्धनम् अर्वारगन्धादमुत्रमक्ष्यमामृतात् ओं त्र्यम्बकं यजामहे सुगन्धि वृष्टिवर्धनम् अर्वारगन्धादमुत्रमक्ष्यमामृतात् नमः शिवाय महारुद्रप्रतिवल्लभाय शिवाय महादेवाय बिल्वदं समर्पयामि। त्र्यम्बकं यजामहे सुगन्धि वृष्टिवर्धनम् अर्वारगन्धादमुत्रमक्ष्यमामृतात् नमः शिवाय महारुद्राय पार्वतीवल्लभाय शिवाय महादेवाय बिल्वदं समर्पयामि। नमः शिवाय महारुद्राय शिवाय महादेवाय खण्डेश्वराय सर्वमङ्गलतार्थे सपरिवारस्य सर्वमभीष्टप्रणार्थे अखण्डेश्वराय बिल्वदं समर्पयामि। बिल्वदलार्थे पुष्पं षडः ओं शिरस्ते लक्ष्मीस्य वदनापहरात्र पारुशलखेत्राणविष्णुविशाणमुनिशाण सर्वलोकविशाणम् अनुकलाशनिधिभमसङ्गसकलां धृजडामण्डितां नासालोकरतत्परं विरासनाध्यासिनं मुद्राटङ्गकुरङ्गजनविलसतः प्रभुपाणिप्रसन्नाननां वक्ष्याबद्धसुनिवृत वन्दे महेशः प्रियम्। अथ वक्ष्य महेशस्य मन्त्राणां सर्वसिद्धिदा यब्रुवामृषे प्राप्त शिवसञ्जोजसः। नमः शिवाय महारुद्रप्रतिवल्लभाय श्रीशिवाय महादेवाय बिल्वदं समर्पयामि। शिरसि पुष्पाणि शिरस्य लक्ष्मीशिवदनावहराद्रपरुषनखेत्राणि लोकेशनवियादेशनविषाणं विषाण सर्वलोकविषाणं नमः शिवाय महारुद्राय प्रतिवल्लभाय श्रीशिवाय महादेव विश्वभूषणं शिरस्य लक्ष्मीशिवदना महाराद्रपरुषनखेत्राणि विष्णुवियादेशनविषाणं विषाण सर्वलोकविषाणं। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ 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 तत्पुरुषाय विद्महे महादेवाय धीमहि तन्वरुद्र प्रचोदय शिवाय महारुद्राय प्रतिवल्लभाय अखण्डलेश्वराय बिल्वदलं समर्पयामि। बिल्वदलार्थे पुष्पमोषणं सरस्वती लक्ष्मीश्च वदना बहाराद्र परुषणक्षेत्राणि विष्णुबिजादिष्णुविषाण मनुविषाण सर्वलोकविषणं श्री श्रीदेवाय महादेवाय पुष्पमोषणं सरस्वती लक्ष्मीश्च वदना बहाराद्र पारुषणक्षेत्राणि विष्णुबिजादिष्णुविषाण मनुविषाण सर्वलोकविषणं नमः शिवाय महारुद्राय अखण्डलेश्वराय बिल्वदलं समर्पयामि। बिल्वदलार्थे पुष्पमोषणं। କେତେ ମିନିଟ୍ ହେଇଯିବ ଆମ ସେଟା ରେକର୍ଡ଼ ହବା? ସେଟା 1 ଆୱାର କଲେ ବି ଚଳିବ ନା? ତାପରେ ବହି ପଢ଼ାଟା ଛାଡ଼ିବା ଆଉ। ଭିଡ଼ିଓରେ ସେମିତି କିଛି ନାହିଁ। ଭିଡ଼ିଓରେ ସେମିତି କିଛି ନାହିଁ, ଯେତେ ଟାଇମ୍ ଛାଡ଼ିପାରିବ। ଆପଣଙ୍କ MB ଉପରେ ନିର୍ଭର କରେ ଆଉ। ଆପଣଙ୍କ ଡାଟା ଉପରେ ନିର୍ଭର କରେ ଆଉ। ସେ ଜାଣିନି। ବହି ପଢ଼ିଲା ବେଳକୁ ଛାଡ଼ିଲେ ହବ। ଆମ କ୍ୟାମେରା ଆଙ୍ଗେଲ୍ ଆସୁନାହିଁ କିଛି। କୋଉଠି ରଖିଲେ କେମିତି ହବ କ'ଣ ଆଉ ଜଣେ ଦରକାର। ଗଣ୍ଡ ପୁରୁଷ ପୁରୁଷେଶ୍ୱରୀ ଦେବାନଂ ସମାନ ସହସ୍ରଣ ସତନ ଜନସ୍ୟାୟ ମହାରୁଦ୍ରାୟ ପରଦେବଲ୍ଲଭାୟ ଶିବାୟ ମହାଦେବ ଦୁର୍ବାଦ୍ରାକ୍ଷି ବିଷ୍ଣୁ ବିଷ୍ଣୁ ଶିବାୟ ମହାରୁଦ୍ରାୟ ଦେବାୟ ମହାଦେବ ନମଃ ଶିବାୟ ମହାରୁଦ୍ରାୟ ଖଣ୍ଡଳେଶ୍ୱରାୟ ନମଃ ଖଣ୍ଡଳେଶ୍ୱରାୟ ମହାଦେବ ଖଣ୍ଡଳେଶ୍ୱରାୟ ତ୍ରାଝ यः गच्छतिष्ठत्राधिष्ठान कुरु मम पूजा गृहाणाम् आवाहनादि समुद्रादशतं सर्वै नमः शिवाय महारुद्राय खण्डलेश्वराय आसनं नमः नमः शिवाय महारुद्राय खण्डलेश्वराय पादासनं नमः नमः शिवाय महारुद्राय खण्डलेश्वराय पाद्यं नमः नमः शिवाय महारुद्राय खण्डलेश्वराय श्रीशरिहोदं नमः नमः शिवाय महारुद्राय खण्डलेश्वराय हृदिगन्धं नमः शिरस पुष्पाणि षड्धमं स्वाहा दीपं स्वाहा धूपदिमन्यमल्यार्थिहृदयाजुम्नं सदाशवन्धद्वारधरदुष्टवान्तपुष्टकरीक्षणि ईश्वरी सर्वभूतानुद्रदृश्यं सुन्दर्यवृद्धमिश्वनाशवता प्रञ्जभागस्य धारसुनजि कष्टे वन्दनि पुण्यानि सरस्वते लक्ष्मीश्च वदनाय पारुषणक्षेत्राणि विष्णुप्रियादि श्रीविषाणमनुविषाण सर्वलोकमिश्रम कण्डत कण्डत परहन्ति पुरुषा पुरुषस्परिदेवान् सहस्रं सतेन चर्म शिवाय महारुद्राय खण्डलेश्वराय दुर्वाद्राय विष्णु शरणं शिवाय महारुद्राय खण्डलेश्वराय दीपं सर्वयामि दीपं सर्वं वनस्पति हरिय नाड्य सुमनहरामयान्तं भक्त्या गृहाणं प्रविशनं शिवाय। ଇଏ କରିଦେଇକି ଆଉ ଟିକେ ଷ୍ଟାର୍ଟ କରନ୍ତୁ ବହିଟା।